संस्कृत EPG पाठशालायां भवतां समेषां हार्दिकं स्वागतम्। अहं मीरा द्विवेदी दिल्लीविश्वविद्यालयस्य संस्कृतविभागे सहाचार्या अस्मि। अद्य वयं वेणीसंहारस्य अन्यान् कतिपयान् श्लोकान् पठिष्यामः। विगतपाठे अस्माभिः अधीतं यत् गान्धारी धृतराष्ट्रौ स्वपुत्राणां निधनेन अतीव दुःखितौ स्तः। उभौ यदा दुर्योधनस्य मूर्छाविषये शृणुतः तदा तस्य कुशलं ज्ञातुं तस्य समीपम् आगच्छतः। उभौ दुर्योधनं युद्धात् वारयितुं प्रयत्नं कुरुतः। गान्धारी कथयति यत् त्वम् एव आवयोः एक एव मार्गोपदेशकः अवशिष्टः, अतः राज्येन जयेन वा किं करणीयं, त्वं चिरञ्जीवः। धृतराष्ट्रः अपि तम् अवबोधयति यत् अद्यापि युधिष्ठिरः स्व अनुजानां निधनस्य आशङ्कया ग्रस्तः वर्तते, अतः यदा त्वं स्वपणानुसारं सन्धिप्रस्तावं करिष्यति तदा सः अवश्यमेव तव सन्धिप्रस्तावं स्वीकरिष्यति। अतः सम्प्रति सन्धिं कृत्वा शान्तिभावेन वर्तनीयः। अतः सन्धिं कृत्वा शान्तिभावेन आवयोः परिपालनं करणीयम्। अनन्तरं दुर्योधनः तयोः परामर्शं न अनुमोदयति। सः सन्धिकरणाय न तत्परः भवति। एतस्मिन् अन्तराले कर्णस्य वधस्यपि सूचना प्राप्यते, यथा शून्येनैव रथेन याति शिबिरं शल्यः कुरून् शल्ययन् इति रूपेण। तदनन्तरं भीमार्जुनौ पाण्डवपक्षस्य विजयेन अतीव प्रसन्नौ स्तः। उभौ एकरथारूढौ दुर्योधनं पृच्छन्तौ तस्य शिबिरम् आगच्छतः। भीमः पादवन्दनव्याजेन स्वश्लाघापरैः वाक्यैः गान्धारीं धृतराष्ट्रं च उद्वेजयति। तस्य आत्मश्लाघापरैः वाक्यैः क्रुद्धः दुर्योधनः अपि तस्य भर्त्सनां करोति। एवम् उभयोः मध्ये वाक्कलहः चर्मारूढे स्थितः दृश्यते। एतदनन्तरम् अद्य पठिष्यामः। सर्वप्रथमम् इदं पद्यं द्रष्टव्यं। कुर्वन्त्वाप्ताहतानां रणशिरसि जनाः भस्मसात् देहभारान् अश्रून् मिश्रं कथञ्चित् ददतु जलममी बान्धवा बान्धवेभ्यः मार्गन्तां ज्ञातिदेहान् हत नरगहने खण्डितान् गृद्धकङ्कैरस्तम्भास्वान् प्रयातः स रिपुभिरयं सङ्गृह्यन्तां बलानि। भीमदुर्योधनयोः वाक्कलहमध्ये नेपथ्येन युद्धविरामस्य सूर्यास्तङ्गमनस्य च सूचना प्रदीयते यत् अस्तम्भास्वान् प्रयाति सह रिपुभिरयं सङ्गृह्यन्तां बलानि। अतः युद्धविरामः एतेन श्लोकेन सूच्यते। कथ्यते यत् कुर्वन्त्वाप्ताहतानां रणशिरसि जनाः भस्मसात् देहभारान्। आप्ताः जनाः रणशिरसि हतानां देहभारान् अग्निसात् कुर्वन्तु। रणशिरसि युद्धमुखे युद्धक्षेत्रे हतानां मृतानां देहभारान् शरीरसङ्घान् आप्ताः जनाः बन्धुबान्धवाः स्व आत्मीयाः जनाः स्वकीयाः जनाः बान्धवाः एवं भूतान् शरीरसङ्घान् अग्निसात् कुर्वन्तु वह्निसात् विदधन्तु। अर्थात् ये युद्धभूमौ मृता तेषां शरीराणि वह्निसात् कुर्वन्तु। तथा च
अश्रून् मिश्रं जलम्, अश्रून् नेत्रसलिलयुक्तं जलाञ्जलिम्, अमी बान्धवाः ये मरणाय अवशिष्टाः एवं भूताः अमी बान्धवाः बन्धुवर्गाः जलाञ्जलिं तेभ्यः समर्पयन्तु। अन्यच्च किं करणीयं? कथ्यते मार्गन्तां ज्ञातिदेहान्, ज्ञातिदेहान् परिचितान्, बन्धुवर्गान् ज्ञातिदेहान् परिचितकायान् मार्गन्ताम् अन्विष्यन्तु। ये युद्धभूमौ क्षतविक्षताः सञ्जाताः परं मरणाय अवशिष्टाः ते न मृताः एवं भूताः जनाः अन्विष्यन्ताम्। कुत्र? हत नर गहने, हत ही नर ही गहने भीषणे युद्धक्षेत्रे। हत नर गहने, यथा भीषणं वनं वर्तते तत्र कस्यापि अन्वेषणम् अतीव दुष्करं भवति, अतएव हत नर गहने मृतमनुष्यव्याप्ते रणक्षेत्रे स्वजनाः ज्ञातिदेहान् परिचितजनानां कायान् अन्विष्यन्तु। कीदृशान् देहान्? गृध्रकङ्कैः खण्डितान्, गृध्रचिल्लकादिपक्षिभिः मांसभक्षिभिः पक्षिभिः छिन्नान्, खण्डितान् छिन्नान् ज्ञातिदेहान् मार्गन्ताम् अन्विष्यन्तु। यतो हि भास्वान् अस्तं प्रयातः, अत्र अस्तं प्रयातः इति श्लिष्टं पदं रिपुभिः इत्यनेन सह अस्तं प्रयातः विनाशं मरणम् अर्थः, तदनन्तरं सूर्येण सह अस्तं इत्यर्थस्य अस्ताचलगमनं। तात्पर्यमस्ति यत् नेपथ्यात् भीमार्जुनौ सम्बोध्य सायङ्कालात् युद्धविरामः युधिष्ठिरस्य आदेशानुसारं सूच्यते यत् सम्प्रति सूर्यः अस्ताचलं गतः, तेन सह मम शत्रवः अपि अस्तं गताः विनष्टा वा, अतः सैन्यं शिबिरं प्रति प्रत्यावर्तनीयम्। अत्र यद्यपि शत्रुपक्षे अस्तङ्गमनं मरणेन विनाशः, सूर्यपक्षे अस्ताचले अदृश्यत्वं, तथापि शब्दसाम्यात् प्रयोगः। आत्मीयाः जनाः युद्धे मृतानां स्वजनानां देहसमूहान् अन्विष्य तान् भस्मीकुर्वन्तु। स्वजनानां मृत्युना विषादग्रस्ताः बान्धवाः येन केन प्रकारेण साहसं सञ्चित्य मृतेभ्यः स्वबन्धुवर्गेभ्यः जलाञ्जलिं समर्पयन्तु। यद्यपि इदं कार्यं न सुकरम्, अतः उक्तम् अश्रून् मिश्रं कथञ्चित् ददतु जलममी बान्धवा बान्धवेभ्यः इति। युद्धे प्रतिदिनम् असङ्ख्याः योद्धारः वीरगतिं प्राप्नुवन्ति। यथा दुर्गमे कान्तारे कस्यापि जनस्य अन्वेषणं कठिनं भवति, तथा मृतमनुष्यैः व्याप्तायां युद्धभूमौ मांसभक्षिभिः पक्षिभिः छिन्नदेहानां स्वपरिचितानां जनानाम् अन्वेषणम् अतीव दुष्करम् अस्ति। तथापि बान्धवाः तान् अन्विष्य तेषाम् उपचारं कारयन्तु इति भावः। श्लोके संह्रियन्तां बलानि एतेन पदसमूहेन रात्रिकारणाद् युद्धविरामः सूच्यते। अत्र एकतः शत्रुनाशात् उत्साहस्य प्रतीतिः जायते, अपरतः अश्रून् मिश्रं कथञ्चित् ददतु जलममी बान्धवा बान्धवेभ्यः इति रूपेण शोकस्यापि अनुभूतिः भवति। अतः शोकोत्साहयोः अत्र भावसन्धिः वर्तते। अस्मिन् पद्ये एव उक्तं प्रथमः शत्रवः अस्तं याताः तदनन्तरं भास्वान्, परं सः शब्दप्रयोगेन रिपुभिः सह भास्वतः अस्तङ्गमनस्य उल्लेखात् अतिशयोक्तिमूलकः प्रयोगोऽयम्, अतः सहोक्तिः अलङ्कारः। अस्य लक्षणं साहित्यदर्पणे प्रोक्तं सहार्थस्य बलादेकं
यत्र स्याद् वाचकं द्वयोः सा सयोक्तिर्मूलभूतातिशयोक्तिर्यदा भवेत्। सशब्दप्रयोगेन द्वयोः सहभावत्वेन कथनम् अत्र वर्तते, परं तस्य मूले अतिशयोक्तिः अवश्यं भवेत्। एवमेव बान्धवा बान्धवेभ्यः, अत्र लाटानुप्रासो अस्ति, यतोहि बान्धवाः बान्धवेभ्यः अत्र तात्पर्यमात्रेण भिन्नयोः शब्दयोः आवर्तनं विद्यते। छन्दः स्रग्धरा, यस्य लक्षणं म्रभ्नैर्यानां त्रयेण त्रिमुनियतियुता स्रग्धरा कीर्तितेयम्। अत्र शत्रूणां समाप्तत्वात् विरोधस्य प्रशमनात् अवमर्शसन्धेः शक्तिनामकं सन्ध्यङ्गं साहित्यदर्पणे उक्तम्। अस्य लक्षणं शक्तिः पुनर्भवेत् विरोधस्य प्रशमनम्। अन्यः श्लोकः द्रष्टव्यः। कर्णक्रोधेन युष्मद्विजयिधनुरिदं त्यक्तमेतान्यहानि प्रौढं विक्रान्तमासीद् वन इव भवतां शूरशून्ये रणेऽस्मिन् स्पर्शं स्मृत्योत्तमाङ्गे पितुरनवजितन्यस्तहेतेरुपेतः कल्पाग्निः पाण्डवानां द्रुपदसुतचमूघस्मरो द्रोणिरस्मि। यदा युद्धविरामस्य घोषणा क्रियते तदा तच्छ्रुत्वा दुर्योधनपार्श्वतः निर्गच्छन्तौ भीमार्जुनौ दृष्ट्वा योद्धुकामः अश्वत्थामा तौ सम्बोध्य वक्ति। अन्वयः अस्य एतानि अहानि कर्णक्रोधेन युष्मद्विजयिधनु इदं त्यक्तमेतान्यहानि। अस्य एतानि अहानि कर्णक्रोधेन युष्मद्विजयि इदं धनु त्यक्तं शूरशून्ये अस्मिन् वने इव रणे भवतां विक्रान्तं प्रौढमासीत् अनवजितन्यस्तहेतेः पितुः उत्तमाङ्गे स्पर्शं स्मृत्वा पाण्डवानां कल्पाग्निः द्रुपदसुतचमूघस्मरः द्रोणिः उपेतः अस्मि। पदशः अर्थः द्रष्टव्यः। एतानि इमानि अहानि दिनानि अद्यपर्यन्तं, युद्धे अद्यपर्यन्तं कर्णक्रोधेन, कर्णक्रोधेन अङ्गराजं प्रतिकोपेन, कर्ण इति अङ्गराज, अङ्गराजं प्रतिकोपेन युष्मद्विजयी भवद्विजेत्री इदम् एतत् धनुः चापं त्यक्तं विसृष्टं शूरशून्ये वीरविहीने अस्मिन् एतस्मिन् वने अरण्ये इव सदृशं रणे समरे। शूरशून्ये अस्मिन् वने इव रणे अर्थात वीरविहीने एतस्मिन् अरण्ये सदृशं समरे युद्धे भवतां पाण्डवानां विक्रान्तं शौर्यं प्रौढं चरमम् आसीत् अभूत्। अनवजित न्यस्तहेतेः अपराजित त्यक्तास्त्रस्य पितुः जनकस्य उत्तमाङ्गे ललाटे स्पर्शम्, अत्र लक्षणया केशानां कर्षणं स्मृत्वा विचिन्त्य। अपराजित त्यक्तास्त्रस्य जनकस्य ललाटे केशानां कर्षणं स्मृत्वा विचिन्त्य पाण्डवानां पाण्डुपुत्राणां कृते कल्पाग्निः प्रलयानलः द्रुपदसुतचमूघस्मरः, द्रुपदसुतः दृष्टद्युम्नः, द्रुपदसुतचमूघस्मरः दृष्टद्युम्न सैन्यभक्षकः द्रोणिः द्रोणपुत्रः उपेतः प्राप्तः अस्मि। अत्र अश्वत्थाम्नः तात्पर्यम् अस्ति यत् कर्णेन पूर्वम् उक्तं मूढ दुःखितस्याश्रुपातः एवं भूतैः कर्णस्य वचोभिः दुर्योधनस्य च कर्णपक्षपातं निरीक्ष्य क्रुद्धेन अश्वत्थाम्ना प्रतिज्ञातः यत् यावत्पर्यन्तं कर्णः जीवति तावत्पर्यन्तं शस्त्रं नैव ग्रहीष्यामि। सम्प्रति कर्णस्य मृत्योः अनन्तरं सः पितुः द्रोणस्य घातुकानां पाञ्चालानां पाण्डवानां च विनाशाय कृतनिश्चयः पुनः दुर्योधनस्य समीपम् उपस्थितः। नेपथ्याद् एव ततः निर्गच्छन्तौ भीमार्जुनौ दृष्ट्वा असौ तौ तर्जयति। कर्णं प्रति कोपकारणाद् अहं युद्धक्षेत्रात् दूरम् आसम्। युष्मासु विजयदायी धनुरपि मया कर्णमृत्युपर्यन्तं त्यक्तं।
कर्णक्रोधे युष्मद्विजयी धनु इदं त्यक्तम्। अस्य तात्पर्यं वर्तते यत् युष्मासु विजयदायी धनुरपि मया कर्णमृत्युपर्यन्तं त्यक्तम्। अद्यावधि युष्माकं शौर्यं चर्मोत्कर्षारूढम् आसीत्, यतोहि युद्धक्षेत्रं वनमिव वीरेभ्यः रहितमासीत्। शून्येषु केन शूराः भवन्ति? आजीवनम् अपराजितस्य पुत्रशोकात् शस्त्रत्यागिनः आत्मनः पितुः केशकर्षणं स्मृत्वा सम्प्रति पाण्डवानां विनाशाय प्रलयाग्निरिव धृष्टद्युम्नस्य सेनायाः भक्षकस्वरूपोऽहं द्रोणपुत्रः अश्वत्थामा आगतोऽस्मि। अर्थात् अद्यावधि कौरवसेनायां शूरवीरो नासीत्, सम्प्रति अहं पाण्डवानां पाञ्चालानां च विनाशाय समुपस्थितोऽस्मि। एतस्मिन् श्लोके ओजः गुणः वीररसश्च विद्यते। अश्वत्थाम्नि कल्पाग्नेः आरोपाद् अत्र रूपकालङ्कारः। छन्दः स्रग्धरा एव। अन्यः श्लोकः तीर्णे भीष्ममहो दधौ कथमपि द्रोणानले निर्वृते कर्णाशी विषभोगिनी प्रशमिते शल्ये च याते दिवं भीमेन प्रियसाहसेन रभसाद् अल्पावशेषे जये सर्वे जीवितसंशयं वयममी वाचा समारोपिताः। भीमेन प्रतिज्ञा कृता यत् अद्य दुर्योधनं हनिष्यति, विफले सति अग्निं प्रवेक्ष्यति। अस्य प्रतिज्ञापूर्तिविषये सन्दिहानः युधिष्ठिरः निजचिन्तां प्रकटयति। कथयति सर्वप्रथमम् अन्वयः द्रष्टव्यः। कथमपि भीष्ममहो दधौ तीर्णे द्रोणानले निर्वृते कर्णाशी विषभोगिनी प्रशमिते शल्ये दिवं याते च जये अल्पावशेषे प्रियसाहसेन भीमेन रभसात् वाचा अमी वयं जीवितसंशयं समारोपिताः। अत्र युधिष्ठिरः कथयति यत् कथमपि भीष्ममहो दधौ तीर्णे, कथमपि केनापि प्रकारेण भीष्ममहो दधौ गाङ्गेयरूपस्य महासागरे, महोदधि महासागरः, भीष्ममहोदधौ भीष्मरूपमहोदधौ गाङ्गेयरूपमहासागरे तीर्णे पारङ्गते द्रोणानले द्रोणरूपस्याग्नौ निर्वृते निर्वापिते कर्णाशी विषभोगिनी अंगराजरूपस्य विषधरस्य प्रशमिते शान्तिं याते शल्ये मद्रराजे दिवं याते स्वर्गं गते, दिवं स्वर्गं याते गते च जये विजयलाभे अल्पावशेषे न्यूनमात्रावशिष्टे प्रियसाहसेन दुस्साहसिनां भीमेन भीमसेनेन रभसात् त्वरया वाचा वचनेन अमी एते सर्वे वयं भ्रातारः जीवितसंशयं प्राणसङ्कटं यथा स्यात् तथा समारोपिताः प्रापिताः। तात्पर्यमस्ति यत् भीष्मस्योपरि विजयः महासागरस्य तरणमिव आसीत्। भीष्मस्योपरि विजयः महासागरस्य तरणमिव, द्रोणस्योपरि विजयः दावानलस्य निर्वापणमिव, कर्णस्योपरि च विजयः भयङ्करस्य विषधरस्य प्रशमनमिव आसीत्। परं येन केनापि प्रकारेण एतेषाम् उपरि अस्माभिः विजयः प्राप्तः, शल्योऽपि स्वर्गं प्रापितः। अधुना दुर्योधनस्य जीवितत्वात् विजयः न्यूनमात्रमेव अवशिष्टः। परं दुस्साहसिना भीमसेनेन आवेगात् अद्यैव यदि दुर्योधनं न हन्मि तदा अग्निं प्रवेक्ष्यामि इति नूतनया प्रतिज्ञया अस्माकं सर्वेषां प्राणानां सङ्कटं समुपस्थापितं। सम्भावना अस्ति, युधिष्ठिरः सम्भावनां प्रकटीकरोति यत् भीमस्य प्रतिज्ञां श्रुत्वा दुर्योधनः आत्मानं गोपाययिष्यते। प्रतिज्ञापूर्तिं विना भीमोऽपि अग्निं प्रवेक्ष्यति, तं विना अहमपि न जीवनं धारयिष्यामि, मां विना कोऽपि ममानुजः नैव प्राणान् धारयिष्यति। एवं भीमेन अत्युत्साहेन अस्माकं सर्वेषां प्राणाः सन्देहे पातिता। अत्र एतस्मिन् श्लोके चिन्ताव्यभिचारी भावस्य प्राधान्येन व्यक्तिः वर्तते, अतः एतेन भावध्वनि अत्र वर्तते। भीष्मस्य उपरि महोदधेः, द्रोणस्य उपरि अनलस्य, कर्णस्य च उपरि
आशीविषभोगिनः आरोपात् अत्र रूपकालङ्कारः। छन्दः शार्दूलविक्रीडितं लक्षणं यस्य सूर्याश्वैर्यदिमः सजौ सततगाः शार्दूलविक्रीडितं। नाटकस्य एतस्मिन् भागे कार्यस्य मध्ये विघ्नस्य प्राप्तिकारणात् अवमर्शसन्धेः विरोधननामकं सन्ध्यङ्गं यथा साहित्यदर्पणे लक्षणं प्रतिपादितं कार्यात्ययोपगमनं विरोधनम् इति स्मृतम्। अपरः श्लोकः द्रष्टव्यः। जन्मेन्दो अमले कुले व्यपदिशस्यद्यापि धत्से गदां मां दुःशासनकोष्णशोणितसुराक्षीवं रिपुं भाषसे दर्पान्धो मधुकैटभद्विषिहरावप्युद्धतं चेष्टसे मत्त्रासान् नृपशो विहाय समरं पङ्केऽधुनालीयसे। दुर्योधनः जलस्तम्भनीं विद्यया सरोवरे आत्मानम् आच्छाद्य तिष्ठति। तदा भीमः तं बहिः आनेतुम् उत्तेजनात्मिकया वाचा वदति। अन्वयः नृपशः इन्दोः अमले कुले जन्म व्यपदिशसि अद्यापि गदां धत्से दुःशासनकोष्णशोणितसुराक्षीवं मां रिपुं भाषसे दर्पान्धो मधुकैटभद्विषिहरौ अपि उद्धतं चेष्टसे मत्त्रासात् समरं विहाय अधुना पङ्केलीयसे। पदशः अनुवादः। नृपशो रे नरपशो इन्दोः चन्द्रमसः अमले निर्मले कुले वंशे जन्म आविर्भावं व्यपदिशसि कथयसि। रे नरपशो चन्द्रमसः निर्मले कुले निज आविर्भावं कथयसि। अद्यापि अधुनापि गदां गदा नामकम् आयुधं धत्से धारयसि। दुःशासनकोष्णशोणितसुराक्षीवं दुःशासनस्य मन्दोष्णं रुधिरं तदेव मदिरा तया क्षीवम् अर्थात् मत्तं। दुःशासनस्य मन्दोष्णं रुधिरं तदेव मदिरा तया मत्तं। मां भीमं रिपुं शत्रुं भाषसे वदसि। दर्पान्धः अहङ्कारान्धः अर्थात् विवेकहीनः सन् मधुकैटभद्विषि मधुकैटभ नामकासुरयोः शत्रौ हरौ श्रीकृष्णे अपि उद्धतम् उत्शृङ्खलं चेष्टसे यतसे मत्त्रासात् मम भयात् समरं संग्रामं विहाय परित्यज्य अधुना सम्प्रति पङ्के कर्दमे लीयसे प्रच्छन्नोऽसि। अत्र भीमस्य तात्पर्यमस्ति यत् कथमपि दुर्योधनः केनापि प्रकारेण सरोवरात् बहिरागच्छतु। अतः भीमः कटुभाषणेन सरोवरे निलीयमानं दुर्योधनम् उत्तेजयितुं चेष्टते, यतोहि सः सरोवरात् बहिरागत्य युद्धं कुर्यात्। युद्धे भवति सति सः तस्य उर्भङ्गं कृत्वा निजप्रतिज्ञां पूरयितुं पारयिष्यति। अतः कथयति रे नरपशो चन्द्रस्य विमले वंशे स्वजन्म वदसि सम्प्रति गदां धारयसि दुःशासनस्य मन्दोष्णं रुधिररूपमदिरापानेन मत्तं मां भीमं शत्रुं विजल्पसि। अहङ्कारेण मधुकैटभसंहारकेण कृष्णेन अपि धृष्टतां करोषि। इदानीं मम भयात् युद्धस्थलं विहाय कर्दमे निलीनस्तिष्ठसि। भीमस्य अभिप्रायोऽस्ति यत् चन्द्रवंशे जन्मत्वात् त्वं निजाभिजात्यस्य गर्वं करोषि। निशस्त्रोऽपि नास्ति। यः शस्त्रं धारयति स नैव युद्धात् पलायते। तव भ्रातुर्हन्ता अयं भीमः तव पुरतस्तिष्ठति। साहसप्रियोऽसि चेत् मां व्यापाद्य प्रतिशोधं पूरय। सः दुर्योधनस्य विवेकहीनतामपि उद्घाटयति यत् सः कृष्णस्य यथार्थस्वरूपं न जानाति, अतः तस्य बन्धनाय अशिष्टम् आचरति। यदा श्रीकृष्णः सन्धिप्रस्तावं गृहीत्वा कौरवसभायां गतः तदा दुर्योधनेन कृष्णस्य बन्धनाय प्रयासः कृतः। अतः सः कथयति यत् कृष्णस्य यथार्थस्वरूपं सः न जानाति, अतः तस्य बन्धनाय अशिष्टम् आचरति। अतः शस्त्रधारी त्वं कथं युद्धात् पलायनं कृत्वा सरोवरे आत्मानम् आच्छाद्य निजचन्द्रवंशं कलङ्कयसि।
अत्र रौद्ररसः शोणितस्य उपरि सुरायाः आरोपाद् अत्र रूपकालङ्कारः। अमले कुले जन्मत्वादपि पङ्के निलीनस्य विरूपकर्मकरणत्वात् विस्मालङ्कारः अपि अत्र शार्दूलविक्रीडितं छन्दः। नाटकस्य एतस्मिन् भागे अवमर्शसन्धेः द्युतिनामकं सन्ध्यङ्गं यस्य लक्षणं तर्जनोद्वेजने प्रोक्ता द्युतिः। अत्र भीमः दुर्योधनं तर्जयति अस्मात् कारणात्। पूर्यन्तां सलिलेन रत्नकलशा राज्याभिषेकायते कृष्णात्यन्तचिरोज्झिते तु कबरीबन्धे करोतु क्षणं रामे शातकुठारभास्वरकरे क्षत्रद्रुमोच्छेदिनी क्रोधान्धे च वृकोदरे परिपतत्याजौ कुतः संशयः। जलस्तम्भनी विद्याया आश्रयेण सरोवरे निलीनस्य दुर्योधनस्य सङ्केतं ज्ञात्वा भीमः तेन सह युध्यते। तयोः युद्धस्य मध्ये श्रीकृष्णः विजयस्य निश्चयात् मङ्गलोत्सवस्य समारम्भान् कर्तुं सन्देशं युधिष्ठिराय प्रहिणोति। पाञ्चालकः श्रीकृष्णस्य सन्देशं युधिष्ठिरं श्रावयति। अन्वयः ते राज्याभिषेकाय रत्नकलशा सलिलेन पूर्यन्ताम्। कृष्णा तु अत्यन्तचिरोज्झिते तु कबरीबन्धे क्षणं करोतु। शातकुठारभास्वरकरे क्षत्रद्रुमोच्छेदिनी रामे क्रोधान्धे च वृकोदरे आजौ परिपतति कुतः संशयः। अनुवादः ते तव ते राज्याभिषेकाय रत्नकलशाः सलिलेन पूर्यन्तां ते तव राज्याभिषेकाय राज्ये अभिषेचनाय रत्नकलशाः मणिमयघटाः सलिलेन वारिणा जलेन पूर्यन्तां भ्रियन्ताम्। कृष्णा तु अत्यन्तचिरोज्झिते तु कबरीबन्धे क्षणं करोतु। कृष्णा द्रौपदी तु तावत् द्रौपदी तावत् अत्यन्तचिरोज्झिते दीर्घकालात् परित्यक्ते कबरीबन्धे केशपाशबन्धने क्षणम् उत्सवं करोतु विदधातु। कृष्णा तावत् दीर्घकालात् परित्यक्ते केशपाशबन्धने उत्सवं व्यदधातु। शातकुठारभास्वरकरे निशितपरशुभ्राजमाने हस्ते क्षत्रद्रुमोच्छेदिनी क्षत्रियरूपाणां वृक्षाणां संहारके रामे परशुरामे क्रोधान्धे कोपान्धे च वृकोदरे भीमे आजौ युद्धे परिपतति प्रविष्टे सति कुतः कस्मात् कारणात् संशयः सन्देहः। अत्र कृष्णः सन्देशं प्रेषयति यत् भीमसेनेन समासादिते दुर्योधने भवान् भुवनतलं निष्कण्टकीभूतं परिकलयतु। सम्प्रति कृतं सन्देहेन अतः राज्याभिषेकाय तीर्थानीतजलैः मणिखचितघटाः पूर्णीयाः। द्रौपदी सुदीर्घकालत्यक्ते केशबन्धने हर्षम् अनुभवतु। निशितपरशुदीप्तहस्ते क्षात्रतरून्मूलके परशुरामे तथा कोपकलुषितनेत्रे भीमसेने च संग्रामे अवतरति सति विजयस्य का शङ्का। अर्थात् विजयः सम्प्रति सुनिश्चितः इति भावः। रसः विजयस्य सुनिश्चितत्वात् अत्र वीररसः। अप्रस्तुतस्य रामस्य प्रस्तुतस्य भीमसेनस्य च कुतः संशयः इति एकेन धर्मेण सम्बन्धदर्शनात् अत्र दीपकालङ्कारः। क्षत्रस्य उपरि द्रुमस्य आरोपात् रूपकालङ्कारः अपि अत्र। छन्दः शार्दूलविक्रीडितं। नाटकस्य एतस्मिन् भागे द्रौपदी केशसंयमन युधिष्ठिरराज्याभिषेकयोः सिद्धत्वेन अत्र अवमर्शसन्धेः प्ररोचनानामकः भेदः। प्ररोचना तु विज्ञेया संहारार्थप्रदर्शिनी इति साहित्यदर्पणे। अन्यः श्लोकः ज्ञातिप्रीतिर्मनसि न कृता क्षत्रियाणां न धर्मो रूढं संख्यं तदपि गणितं नानुजस्यार्जुनेन तुल्यः कामं भवतु भवतः शिष्ययोः स्नेहबन्धः कोऽयं पन्था यदसि विमुखो मन्दभाग्ये मयित्थम्। अस्य श्लोकस्य प्रसङ्गः वर्तते यत् बलभद्रेण कृष्णो द्वारकां नीतः इति मुनिवेशधारिणा राक्षसात् श्रुत्वा युधिष्ठिरस्य बलभद्रं प्रति उपालम्भोक्ति इयम्।
ज्ञातिप्रीतिः मनसि न कृता। क्षत्रियाणां न धर्मः अर्जुनेन अनुजस्य तत् अपि सख्यं न गणितं। भवतः शिष्ययोः स्नेहबन्धः तुल्यं कामं भवतु। अयं कः पन्था यत् मन्दभाग्ये मयि इत्थं विमुखः असि। अनुवादः ज्ञातिप्रीतिः ज्ञातिप्रीतिः इति बन्धुस्नेहः मनसि चेतसि न कृता न विचारितः। क्षत्रियाणां राजन्यानां धर्मः आचारः न पालितः। अर्जुनेन किरीटिना सह ममानुजेन सह तवानुजस्य कृष्णस्य तत् ख्यातम् अपि रूढं प्रगाढं सख्यं सौहृदं न गणितं न आकलितं। भवतः तव शिष्ययोः भीमदुर्योधनयोः स्नेहबन्धः प्रीतिपाशः तुल्यः सदृशः कामं यथेच्छं भवतु स्यात्। अयम् एषः कः कथमः पन्था मार्गः यत् अनेन प्रकारेण मन्दभाग्ये भाग्यरहिते मयि इति युधिष्ठिरे इत्थम् एवं विमुखः प्रतिकूलः असि। भावार्थ राक्षसः युधिष्ठिरं कपटवार्तां सूचयति यत् भीमदुर्योधनयोः सुचिरं गदायुद्धम् अभूत्। तदा सहसा उपस्थितस्य बलरामस्य सङ्केतेन दुर्योधनः गदया भीमं व्यापादितवान्। सम्प्रति अर्जुनस्य दुर्योधनेन सह गदायुद्धं प्रचलति। अकुशलत्वात् गदायुद्धे अर्जुनस्य निधनं सम्भाव्य बलरामेण अर्जुनपक्षपाती कृष्णः स्वरथम् आरोप्य द्वारकां नीतः। अतः इदानीम् अर्जुनः असहाय एव गदया युध्यते। दुष्टस्य राक्षसस्य वचनं सत्यं मत्वा अर्जुनस्य जीवनं प्रति शङ्कालुः युधिष्ठिरः बलरामं प्रति उपालम्भं करोति यत् भवता बन्धुस्नेहः चेतसि न विचारितः, क्षत्रियाणां धर्मोऽपि नाचरितः। निजकनिष्ठस्य भ्रातुः कृष्णस्य ममानुजेन किरीटिना सह प्रगाढमैत्री अपि न ईक्षिता। गदायुद्धस्य शिक्षणात् भवतः भीमदुर्योधनयोः उभयोः शिष्ययोः उपरि सदृशं वात्सल्यं भवतु नाम, तथापि केन कारणेन मयि हतभाग्ये भवान् प्रतिकूलोऽभवत्। येन कृष्णं नीत्वा युद्धे अर्जुनम् एकाकिनं विहाय भवान् द्वारकां गतः। ज्ञातिप्रीतिपदेन ध्वन्यते यत् मम अनुजः अर्जुनः भवतः भगिन्याः सुभद्रायाः पतिः अस्ति। सुभद्रासम्बन्धेन भवान् अस्माकं सम्बन्धी, किन्तु अर्जुनस्य साहाय्यं कृष्णम् अर्जुनात् दूरं कृत्वा भवता बन्धुस्नेहानुरूपं कार्यं न कृतम्। क्षत्रियाणां न धर्मः इत्यनेन ध्वनितं यत् भवान् युद्धात् विमुखः आसीत्, कस्यापि पक्षे न अयुध्यत्। तर्हि कथं युद्धस्य चरमावस्थायां दुर्योधनस्य पक्षपाती अभूत्? रूढं सङ्ख्यं तदपि गणितम्। अनेन व्यक्तं यत् अनुजस्य सखा अनुजवद् रक्षणीयो भवति, किन्तु भवता तस्य सम्बन्धस्य अपि रक्षापि न कृता। नूनम् अस्यां घटनायां मम मन्दभाग्यम् एव कारणं वर्तते। एतस्मिन् श्लोके करुणरसः वर्तते। भवतु भवतः अत्र अनेकानां व्यञ्जनानाम् एकदा साम्यत्वात् आवर्तनात् छेकानुप्रासः छन्दः मन्दाक्रान्ता। नाटकस्य एतस्मिन् भागे शोकावेगात् युधिष्ठिरस्य उपालम्बवचनैः पूज्यबलभद्रस्य सम्मानोल्लङ्घनात् तिरस्कारः, अतः अवमर्शसन्देहे द्रवनामकं सन्ध्यङ्गम्। साहित्यदर्पणे अस्य लक्षणम् उक्तं। द्रवो गुरुव्यतिक्रान्तिः शोगावेगादिसम्भवा इति। इत्थम् अद्य अस्माभिः पठितं यत् आरम्भे यत् सायङ्कालत्वात् युद्धविरामः सूच्यते, तथा भीमार्जुनौ दुर्योधनशिबिरात् निर्गच्छतः। अनन्तरम् अश्वत्थामा प्रविशति। सः योद्धुकामः वर्तते। सः पितुः प्रतिशोधपूर्तिं कर्तुम् इच्छति, परं सः दुर्योधनस्य कर्णपक्षपातं सम्प्रति अपि निरीक्ष्य निराशः सन् ततः निर्याति। षष्ठाङ्कस्य प्रारम्भः
युधिष्ठिरस्य चिन्तया भवति, यतोहि सः भीमसेनस्य प्रतिज्ञया चिन्तान्वितः वर्तते। भीमसेनस्य प्रतिज्ञा वर्तते यत् अद्यैव दुर्योधनं हनिष्यामि, अन्यथा अग्निं प्रवेक्ष्यामि। भीमस्य प्रतिज्ञां श्रुत्वा दुर्योधनः आत्मानं गोपाय्य तिष्ठति। परं यदा दुर्योधनस्य सङ्केतं प्राप्यते तदा भीमस्य दुर्योधनेन सह युद्धः भवति। युद्धमध्ये श्रीकृष्णः युधिष्ठिराय सन्देशं प्रेषयति यत् राज्याभिषेकसम्भारः सज्जीकरणीयः, यतोहि विजयः सुनिश्चितः वर्तते। अतः द्रौपदी अपि चिरोज्झितं कौरवीबन्धं करोतु। अनन्तरं सैसेव दुर्योधनस्य मित्रं चार्वाकः मिथ्यासूचनां ददाति यत् अहम् अत्रैव विरामं भजामि। धन्यवादाः।